or the new moon day. And one can also participate online in this powerful process. The Honorable Minister of Defence making an offering of the Panchabhutas or the 5 elements to Dhyanalinga. समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं। गुरुर्ब्रह्मा गुरुर्विष्णु
गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशीर्षाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानां रविपद्धतिभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीस्पतितां समीयो कदाचिदभ्यासो दरेन्द्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टगतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौली रजरत्नकान्ते सरिद्विराज जशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्यातिशंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमाधवाङ्ग्रे स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाच्छपराणाम् अखिलेष्टताभ्यां स्वाहा सहायक्षदुरन्दराभ्यां स्वान्ताच
संसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्यां धूरीकृतानं रविपद्धतेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीस्पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदा हृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टगतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौलिरजरत्नकान्ते सरिद्विराज चषकन्यकाभ्यां नृपद्पदाभ्यां नतलोकवन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकार श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तद्देशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शिक्षरे पृथ्व्यां सर्वमानवाः दृढाचित्या वनस्पति क्षमया दधस्योजसा यते आभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शिक्षरे पृथ्व्यां सर्वमानवाः दृढाचित्या वनस्पति क्षमया दधर्स्योजसा यत्ते आभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शिक्षरे पृथ्व्यां सर्वमानवाः दृढाचित्या वनस्पति क्षमया दधर्स्योजसा यते आभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शिक्षरे पृथ्व्यां सर्वमानवाः दृढाचित्या
शिक्षरेन् पृथ्व्यां सर्वमानवाः दृह्लाचित्या वनस्पति क्षमया ददस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वष्टयः। अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषम् पयस्वानग्नादहि तमसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमसा सृजवर्चसा। अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमवीः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम् यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य
समाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो अयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीठये स्पार्होते नियुद्वत यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो अयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीठये स्पार्होते नियुद्वत हे अमृतं बिभृतो ये हविंषि ये श्रोत्याभिभृतो ये मनुष्या हे अमृतं बिभृतो ये हविंषि ये श्रोत्याभिभृतो ये मनुष्या ध्यावत् पृथिवी भवतं ये श्रोणे ध्यावत् पृथिवी भवतं ये श्रोणे तेनो मुञ्चत मां वासः नमस्तुत्याध्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे नमस्तुत्याध्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे हवींषि सूरीश्वर हवींषि सूरीश्वर भूमिमङ्गलं भूमिमङ्गलं उदकमङ्गलं उदगमङ्गलं अग्निमङ्गलं अग्निमङ्गलं वायुमङ्गलं वायुमङ्गलं गगनमङ्गलं गगनमङ्गलं सूर्यमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जीवमङ्गलं जगतमङ्गलं जगतमङ्गलं देहमङ्गलं देहमङ्गलं मनोमङ्गलं मनोमङ्गलं आत्ममङ्गलं आत्ममङ्गलं भूमिमङ्गलं उदकमङ्गलं अग्निमङ्गलं वायुमङ्गलं गगनमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जगतमङ्गलं देहमङ्गलं मनोमङ्गलं आत्ममङ्गलं सर्वमङ्गलं भवतु
भूमिमङ्गलं भूमिमङ्गलं उदकमङ्गलं उदकमङ्गलं अग्निमङ्गलं अग्निमङ्गलं वायुमङ्गलं वायुमङ्गलं गगनमङ्गलं गगनमङ्गलं सूर्यमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जीवमङ्गलं जगतमङ्गलं जगतमङ्गलं देहमङ्गलं देहमङ्गलं मनोमङ्गलं मनोमङ्गलं आत्ममङ्गलं आत्ममङ्गलं भूमिमङ्गलम् उदकमङ्गलम् अग्निमङ्गलं वायुमङ्गलं गगनमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जगतमङ्गलं देहमङ्गलं मनोमङ्गलं आत्ममङ्गलं सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोशः न वाक्पाणिपादं न चोपस्थपायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ न मे वै मदो नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो विभुत्वा च सर्वत्र Sadhguru and our dignitaries न च सङ्गतं leaving Dhyanalinga now. न मे
towards Adiyogi. शिवोऽहं शिवोऽहं चिदानन्दरूपा All our guests शिवोऽहं शिवोऽहं quite moved by चिदानन्दरूपा the ceremony inside. Anona. Our guests now moving towards Adiyogi, and they'll soon join us here. Nandi, a glimpse of Nandi that you got on your screens. The cavalcade of cars will slowly move towards Adiyogi now. The Honorable Defence Minister, the Chief Minister of Maharashtra, and the Minister of State for Information and Broadcasting and Parliamentary Affairs, L. Murugan. These are glimpses of what has already taken place. The arrival of the Honorable Defence Minister, greeted by Sadhguru, the Abhay Sutra being tied on his wrist. Details of the Surya Kund being explained. The Defence Minister being taken around by Sadhguru. Other guests and dignitaries who are joining them. The offering of the lotus flower into the Urali near Nandi. Offering of the Naidipam at the Trishul. Amrita Fadnavis offering the Naidipam, and now this is tying of the turmeric root by the Honorable Minister of Defence. All at the Linga Bhairavi Devi's temple. Sri Fadnavis now tying, accompanied by his spouse. Adiyogi. And the main stage, as we trees joining us. What a vision. What eternal beauty. Ethereal its form. Shiva is not seen as a god, but as Adiyogi, the first yogi, and the originator of yoga.
a few ceremonies to do. If you recall, ladies and gentlemen, in 2017, the Honorable Prime Minister, Shri Narendra Modi, had unveiled this consecrated, glorious 112-foot face as a tribute to Adiyogi's unparalleled contributions to humanity, which is today the largest of its kind in the world and recognized by the Guinness Book of World Records. The Isha Yoga Center in Coimbatore. Sadhguru has also consecrated and established